ఓం మహాశక్తిరూపం వారాహి వారాహి మహుంకారనాదం వారాహి వారాహి మహాఘోరతాపత్రయహారిణి శైలజ మహాభయప్రహారిణి శక్తిస్వరూపం महाबालबीजं महादीपतेजं वाराहि समेतं भजे अम्बिकेश्वरी नमः वाराह्यै च महामय्यै च नमः शूलिन्यै च खड्गरूपिण्यै च भवभयहारिण्यै च महाशक्तिदीपं वाराहि वाराहि भजे ज्येष्ठ वाराहि वाराहि अद्वैत दुर्गति संहारिणि भीमशक्तं हृदयागमगम्यं हितकारिणि देवी चतुरानन वंदितं दिव्यपादार्चितं पंचतंत्रात्मक परमज्योतिस्वरूपं षड्रसवर्धिनि सर्वदुष्टनाशिनि सप्तमातृकेश्वरी अष्टसिद्धिदायिनि नवरूपसुन्दरी दशदिक्प्रकाशिनि एकवीरमुद्भवम् एकजीवरक्षणं प्रत्यक्षपवित्रं पर्वतप्रसूतम् प्रणतजनपावनं दुर्गमविघ्नहरं सज्जनशरणागत सर्वाभीष्टप्रदं दण्डण्ड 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 दानकदिनदानव ताण्डव भैरवं ततिम्मी तकधिम्मी दिधिम्मी धिमि धिम्मी दुर्गसङ्गीतं दिव्यशक्तिध्वनिबन्धम् ओंकार ह्रीङ्कर शृङ्गारशोभन मन्त्रबीजाक्षरं वाराहि ज्येष्ठाम्बा ऋग्वेदसारस्यं यजुर्वेदतत्त्वं सामगानमाधुर्यम् अथर्वणप्राभात्यं वाकारं मकारं शिखरं विकारं येकारं निराकरसकरसरं महाकालवर्णं महाशूलरूपं महानन्दनादं महाताण्डवभासं वाराहि पीठेश्वरी वरपरं ज्योति वाराहि पीठेश्वरी वैष्णव्यै च भव्याय च भोग्याय च शौन्त्याय च शौर्याय च योग्याय च भोग्याय च कल्याय च कान्ताय च रम्याय च गम्याय च ईशाय च शक्त्याय च सर्व्याय च सर्व्याय च